नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। मायाकल्पितमातृतामुखमृषाद्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकश्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। प्रतिकर्मव्यवस्थोपपादनावसरे केचन प्रश्नाः न्यायामृतकारैः कृताः। तेषां समाधानम् अस्माभिः विचार्यमाणमस्ति। वयम् अस्य प्रकरणस्य अन्तिमे भागे स्मः। दिनद्वये प्रायः इदं प्रकरणम् उपसंहर्तुं शक्यते। गतकक्ष्यायां यत् पठितं तत् किञ्चित् संक्षेपेण उक्त्वा अद्यतनं विचारं पश्यामः। एकः प्रश्नः आसीत् न्यायामृतकाराणाम्। अवच्छिन्नचैतन्ये मूलाविद्या वा तच्छक्तिर्वा नैव स्वीकर्तव्या, यतोहि अवच्छिन्नचैतन्यस्य अविद्याकल्पितत्वं वर्तते। अविद्याकल्पितत्वादेव जडत्वं वर्तते। जडस्य प्रकाशप्रसक्तिर्नास्ति। अप्रसक्तप्रकाशे आवरणं किमर्थं कल्पनीयम् इति प्रश्नः कृतः। यदि तु जडविशिष्टमात्मानम् आवृणोति अविद्या इति उच्यते, तदापि अस्माकं विवेकस्तत्र अपेक्षितः। विशेषणं न आवृणोति, विशेषमात्रम् आवृणोति इति स्थितिः। तर्हि ज्ञानेन किं क्रियते इत्युक्ते, विशेष्यावारकं यदज्ञानं तस्य नाशः क्रियते। तर्हि किं जातं, शुक्तिज्ञानं यदा जायते, शुक्त्याकारवृत्तिर्यदा जायते, तदानीं विशेष्यनिष्ठम् अज्ञानं निवर्तते इति कृत्वा तदानीं सद्यो मोक्षः स्यात्, शुद्धात्मप्रकाशः स्यात् इति एकः आक्षेपः कृतः। तस्य समाधानं सिद्धिकारैरुच्यते। अस्माकं प्रक्रियाविशेषः सम्यक् न गृहीतः, अत एव एतादृशः प्रश्नः आयाति। अस्माभिः अविद्याकल्पिते अवच्छिन्नचैतन्ये अविद्या वा तच्छक्तिर्वा अस्ति इति नोच्यते। अविद्यावरणं चैतन्ये एव, किन्तु जडमपि तस्मिन् चैतन्ये अध्यस्तम् इति कृत्वा अज्ञानस्य जडस्य च सामानाधिकरण्यम् आयाति। तावता जडावच्छिन्नं चैतन्यम् आवृतम् इति व्यवह्रियते। यदा तत्तदाकारवृत्तिर्जायते तदानीं तत्तदवच्छेदेन आवरणस्य अभिभवो भवति, शुद्धात्मप्रकाशो न भवति। तथा च शुक्तिज्ञानेन सकले अज्ञाने निवृत्ते शुद्धात्मप्रकाशः स्यात् इति आपत्तिः न कार्या। अस्मिन्नेव अंशे प्रमाणत्वेन संक्षेप शारीरक श्लोकोपि प्रदर्शितः। आश्रयत्व विषयत्व भागिनी निर्विभाग चितिरेव केवला, पूर्व सिद्ध तमसो हि पश्चिमो नाश्रयो भवति नापि गोचरः इति। इत्युक्ते अवच्छिन्नं चैतन्यम् आवृणोति अविद्या इति न वक्तव्यम्। पूर्व सिद्ध तमसः आश्रयः विषयश्च निर्विभाग चितिरेव केवला। पश्चिमः आश्रय, पश्चिमः इत्युक्ते पश्चादागतः, तस्याः अविद्यायाः आश्रयोऽपि न भवति, अविद्यायाः विषयोऽपि न भवति।
किन्तु शुद्धं चैतन्यमेव अविद्याश्रयः इति प्रमाणत्वेन संक्षेपशारीरकश्लोकः प्रदर्शितः। अनन्तरम् अद्वै किम् अद्वयसङ्ग्रहे अद्वैतशासने सङ्ग्रहं प्रदर्शयामि इति समीचीनः एकः श्लोकः इतोपि प्रदर्शितः। बहु निगद्य किमत्र वदाम्यहं शृणुत सङ्ग्रहम् अद्वयशासने सकलवाङ् मनसाति गता चितिः। वस्तुतः चितिः सकलवाङ् मनसाति गता वर्तते, किन्तु आरोपेण सा एव चितिः सकलवाङ् मनस व्यवहारभाक् च भवति इत्युक्ते अवस्थाद्वयं स्वीकृत्य सर्वोऽपि व्यवहारः अस्माभिः सम्पादनीयः वर्तते। तथा च किं जातम्, अविद्यायां सत्यामपि तत्तदवच्छेदेन अविद्यायाः निवृत्तत्वात् न शुद्धात्मप्रकाशः घटाकारवृत्त्या इति उक्तं। तत्र बह्व्यः प्रक्रियाविशेषाः सूचिताः प्राचीनैः आचार्यैः। तदवच्छेदेन आवरणभङ्गः कथम् उपपादितः इत्यत्र ये ये प्रक्रियाविशेषाः प्राचीनग्रन्थेषु उपलभ्यन्ते ते सर्वेपि यथामति अस्माभिः स्वीकर्तुं शक्यन्ते इति सिद्धिकाराणाम् आशयः। तदर्थं तैः सर्वेपि प्रक्रियाविशेषाः संक्षेपेण एकेन शब्देन सूचिताः सन्ति। तत्र अस्माभिः उपसंहारः कृतः आसीत् गतकक्ष्यायां। तस्मात् पंक्तिं पठामि। तस्मात् अविद्यायां सत्यामपि शक्त्यभिभवाद्वा, इयं प्रथमप्रक्रिया। अविद्या वर्तते, अविद्यायाः नानाशक्तयः वर्तन्ते। घटावच्छेदेन शक्त्यभिभवो जातः चेत् घटस्यैव प्रकाशः, न तु शुद्धात्मनः प्रकाशः। इदम् अस्माभिः उपपादनीयमस्ति। प्रश्नः कः कृतः आसीत्, शुक्तिज्ञानेनैव अज्ञाने निवृत्ते शुद्धात्मप्रकाशः स्यात् इति प्रश्नः कृतः। तथा न, तत्तदवच्छेदेन आवरणभङ्गे तस्य तस्यैव विषयस्य प्रकाशः। तर्हि तत्र एका प्रक्रिया, अविद्या तु एका वर्तताम्, तस्याः अविद्यायाः नानाशक्तयः सन्ति। तत्तच्छक्तीनां तत्तदवच्छेदेन अभिभवो भवति। अभिभवो भवति इत्यस्य नाशो भवति इति न अर्थः। कार्य अक्षमत्वम् एव अभिभवपदेन विवक्षितम् अस्ति। अविद्यायाः आवारकत्वं प्रसिद्धम्, अविद्यायाः आवरण सामर्थ्यम् अस्ति, किन्तु वृत्तिदशायां तु आवरणं न करोति। तस्मिन् काले सा शक्तिः अभिभूता भवति। अभिभवः इति पदार्थः ज्ञातव्यः चेत् तस्य समीचीनम् उदाहरणं तर्कसङ्ग्रहादिषु अस्माभिः पठितं वर्तते। सुवर्णस्य तैजसत्वं वर्तते इति कश्चित् विचारः तर्कसङ्ग्रहव्याख्यानेषु वर्तते। तत्र सुवर्णस्य तैजसत्वम् इति सिद्धान्तः। तर्हि भास्वरशुक्लं रूपं क्व गतम्, उष्णस्पर्शः कुतो नानुभूयते इत्यादि प्रश्नाः क्रियन्ते। तत्र समाधानं किम्, उपष्टम्भकद्रव्यं यत् पृथिवीरूपं तदीयगुणेन सुवर्णस्य स्वाभाविकाः गुणाः अभिभूताः भवन्ति। अभिभूताः भवन्ति इत्यस्य न सन्ति इति न, सन्तः अपि न प्रतीयन्ते इति। अभिभवः इत्युक्ते विद्यमानाः अपि तत्काले कार्यं न कुर्वन्ति, तेषां कार्यसामर्थ्यं तत्कालावच्छेदेन नास्ति। अयमेव वस्तुतः परिष्कृतरीत्या वक्तव्यं चेत् अभिभवो नाम अन्यग्रहणप्रयुक्त एतद्ग्रहणाभावः अभिभवः। तद्वत् प्रकृतेऽपि शक्तेर्नाशो भवतु इति अन्या प्रक्रिया, किन्तु शक्तिः वर्ततां, किन्तु तस्याः अभिभवो भवति इति वा स्वीकर्तुं शक्यते इति प्रथमप्रक्रिया अत्र उक्ता। अविद्यायां सत्यामपि शक्त्यभिभवात् सर्वम् उपपादयितुं शक्यते। सर्वं किं किम् उपपादनीयं, तदवच्छेदेन आवरणभङ्गो भवति, सद्यो मोक्षः न भवति, विषयस्तु प्रकाशते। एतत्त्रयम् उपपादनीयं। तत् उपपद्यते किं कृत्वा, अविद्यायां सत्यामपि तत्तदवच्छेदेन तत्तच्छक्त्यभिभवाद्वा इति एका प्रक्रिया। यैः इयं प्रक्रिया नाङ्गीक्रियते, अन्या प्रक्रिया अस्ति तेषां कृते। तूलाज्ञानानि नाना स्वीकर्तव्यानि, तत्र तूलाज्ञानस्य तु नाशो भवति इति स्वीक्रियताम्। तर्हि तूलाज्ञाननाशाद्वा इति। अत्र मूलाज्ञानं तु न नष्टम् इति कृत्वा शुद्धात्मप्रकाशः वारयितुं शक्यते। घटप्रकाशो भवति, घटावच्छिन्नचैतन्यावारकं यत् तूलाज्ञानं तत्तु वृत्त्यवच्छिन्नचैतन्येन वा नाशितम्। अतः तूलाज्ञानं नष्टम् इति कृत्वा घटस्य प्रकाशो भवति, मूलाज्ञानं न नष्टम् इति कृत्वा शुद्धात्मप्रकाशो वा सद्यो मोक्षो वा न भवति इति द्वितीयम्।
तूलाज्ञाननाशाद्वा अवस्थाविशेषप्रत्यवाद्वा कैश्चित् तूलाज्ञानं मूलाज्ञानं तूलाज्ञानम् इति विभागः नाङ्गीक्रियते तैः किं स्वीक्रियते इत्युक्ते मूलाज्ञानस्यैव अवस्थाविशेषाः केचन स्वीक्रियन्ते तर्हि तत्तदवच्छेदेन तत्तदवस्थाविशेषः प्रच्युतो भवति अतः शुद्धात्मप्रकाशः इति न वक्तव्यं तादृशस्थले मूलाज्ञानं तु अस्ति अवस्थाविशेषस्यैव नाशो जातः तथा च घटादेः प्रकाशो भवति सद्यो मोक्षस्तु नास्ति अनन्तरम् एकदेशनाशाद्वा इत्युक्ते अज्ञानस्य अनेके देशाः सन्ति एकदेशः नश्यति तर्हि शुद्धात्मप्रकाशो नास्ति यतोहि इतरदेशावच्छेदेन आवरणं तु अनुवर्तते इत्यपि एका प्रक्रिया भीरुभटवदपसरणं वा शत्रुः यदा वेगेन शक्त्या सामर्थ्येन च आक्रमणं करोति तदानीं भीरवः ये सन्ति सैनिकाः ते पलायन्ते सैनिकाः न म्रियन्ते किन्तु पलायन्ते युद्धं न कुर्वन्ति प्रकृते तद्वदेव वृत्तिकाले अज्ञानं न आवृणोति भीरुभटवत् अज्ञानस्य अपसरणं भवति अग्रे अयं प्रश्नः अत्रैव पृष्टः अस्ति अमूर्तस्य अज्ञानस्य अपसरणं भवितुम् अर्हति वा सैनिकानां तु मूर्तत्वात् तेषाम् अपसरणं भवितुम् अर्हति अमूर्तस्य अज्ञानस्य कथम् अपसरणम् इत्यादि प्रश्नाः सन्ति तेषाम् उत्तरम् अचिरादेव पश्यामः एवम् इयम् एका प्रक्रिया अस्ति भीरुभटवद् अपसरणाद्वा अथवा अन्या प्रक्रिया कटवत् संवेष्टनाद्वा कटः प्रसारितः इति एका स्थितिः तस्यैव कटस्य संवेष्टनं क्रियते चेत् तस्मिन् कटे केनापि उपवेष्टुं न शक्यते कटो न नष्टः किन्तु कटः संवेष्टितः एवमेव अज्ञानं न नष्टं किन्तु वृत्तिकाले संवेष्टितं वर्तते इति वा स्वीकर्तुं शक्यते तर्हि याम् अन्यतमां प्रक्रियाम् आश्रित्य एतत्त्रयम् उपपद्यते इति वदन्ति किं त्रयम् आवरणभङ्गः अनिर्मोक्षः बाधश्च एतत् बाधः इत्युक्ते शुक्तिरूप्यादेः बाधश्च उपपद्यते इति उच्यते पश्यन्तु तस्मात् अविद्यायां सत्यामपि शक्त्यभिभवाद्वा तूलाज्ञाननाशाद्वा अवस्थाविशेषप्रत्यवाद्वा एकदेशनाशाद्वा भीरुभटवदपसरणाद्वा कटवत् संवेष्टनाद्वा आवरणभङ्ग अनिर्मोक्षबाधानाम् उपपत्तिः एतत्त्रयम् उपपद्यते विस्तरेण एतत् सिद्धान्तलेशसङ्ग्रहे प्रतिपादितं वर्तते एतदुपरि एकः प्रश्नः अवस्थाविशेषाणाम् अज्ञान भिन्नत्वं वर्तते वा अज्ञान अभिन्नत्वं वर्तते वा इति प्रश्नं कृत्वा उभयथापि दोषं प्रदर्शयन्ति न्यायामृतकाराः पश्यन्तु का स्थितिः अवस्थाविशेषाणाम् अज्ञान अभिन्नत्वे एकाज्ञानपक्षस्य क्षतिर्भवति यतोहि अवस्थाविशेषाः अनन्ताः सन्ति एते अनन्ताः अवस्थाविशेषाः अज्ञानात् अभिन्नाः इत्युक्ते अनेकानि अज्ञानानि सन्ति इति तस्य आशयो भविष्यति तर्हि एकाज्ञानपक्षस्य हानिर्वर्तते यदि तु एते अवस्थाविशेषाः अज्ञानात् भिन्नाः इति स्वीक्रियते तर्हि अज्ञानं न इत्याशयः अवस्थाविशेषाः अज्ञानात् भिन्नाः तेषु अज्ञानत्वं नास्ति अज्ञानभिन्नत्वमेव वर्तते तदानीं को दोषः तेषाम् अवस्थाविशेषाणां ज्ञानात् साक्षात् निवृत्तिर्न स्यात् इति अवश्यं वक्तव्यं यतोहि ज्ञानम् अज्ञानस्यैव निवर्तकम् इति नियमो वर्तते अवस्थाविशेषाः अज्ञानं वा अवस्थाविशेषाः अज्ञानं न किन्तु अज्ञानात् भिन्नाः तर्हि अवस्थाविशेषाणां ज्ञानात् साक्षात् निवृत्तिर्न स्यात् इति एकः दोषः अपरः दोषः कः इत्युक्ते भ्रमोपादानत्वं च न स्यात् यतोहि अविद्यालक्षणे अस्माभिः पठितं भ्रमोपादानत्वम् अविद्यायाः लक्षणम् अज्ञानस्य लक्षणम् एते अवस्थाविशेषास्तु अज्ञानं न अज्ञानात् भिन्नाः तेषु अज्ञानत्वं नास्ति तर्हि भ्रमोपादानत्वमपि न स्यात् इति द्वितीयो दोषः तृतीयो दोषः तेषाम् इव रूप्यस्य एव उपादाननाशं विना नाशप्रसङ्गश्च अयम् अतिप्रसङ्गः एकः आपादितः अस्ति अवस्थाविशेषाः अज्ञानात् भिन्नाः तर्हि तेषां नाशः कथं भवति इत्युक्ते
उपादाननाशप्रयुक्तः नाशो भवति इति वक्तुं न शक्यते। यतो हि अवस्थाविशेषाणामपि अनाद्यध्यास उपपादनाय अवस्थाविशेषाणामपि अनादित्वं स्वीकर्तव्यम्। अनादित्वं वर्तते इत्युक्ते उपादानकारणं किमपि नास्ति। तर्हि उपादाननाशं विनैव अवस्थाविशेषस्य नाशो भवति इति अवश्यं वेदान्तिना अङ्गीकर्तव्यम्। तर्हि यदि उपादाननाशं विनैव अवस्थाविशेषाणां नाशो भवति इति अङ्गीक्रियते तर्हि तद्वत् शुक्तिरूप्येऽपि स्वीक्रियताम्। शुक्तिरूप्यस्यापि ज्ञानेन साक्षान्नाशो भवतु उपादाननाशं विनैव। वेदान्तिना एतावत्पर्यन्तं किमुक्तमस्ति? शुक्तिज्ञानेन शुक्तिरूप्यस्य उपादानभूतं यत् अज्ञानं तन्निवर्तते, अज्ञानं निवृत्तम् इति कृत्वा तदुपादेयभूतं रूप्यमपि निवर्तते इति एतावत्पर्यन्तं वेदान्तिना प्रक्रिया उक्ता। किन्तु किम् अस्माभिः चिन्तनीयम् अस्ति इत्युक्ते यथा अनादेः अवस्थाविशेषस्य उपादाननाशं विनैव ज्ञानेन साक्षान्निवृत्तिर्भवति तद्वत् रूप्यस्यापि कुतो न भवति। तत्रापि अहमेवम् आपादयामि इति न्यायामृतकाराः वदन्ति। रूप्यस्यापि अज्ञाननाशं विनैव नाशो भवतु इति एकमापादनं। किञ्च शुक्त्यज्ञानं नष्टम् इति अनुभवो वर्तते। सः अनुभवः अपि इदानीम् उपपादयितुं न शक्यते। यतो हि अवस्थाविशेषस्य खलु नाशो जातः। अवस्थाविशेषस्तु अज्ञानात् भिन्नः। तर्हि अज्ञानं नष्टमिति अनुभवो न भवेत्, अवस्थाविशेषो नष्टः इति अनुभवः स्यात्। पश्यन्तु, अवस्थाविशेषस्य अज्ञानात् भिन्नत्वे के दोषाः इति न्यायामृतकारैः उच्यन्ते। तत्र अयमप्येकः दोषः। शुक्त्यज्ञानं नष्टम् इति अनुभवः अस्ति, किन्तु अस्मिन् पक्षे सः उपपादयितुं न शक्यते। यदि अवस्थाविशेषाः अज्ञानस्वरूपाः अज्ञानात्मकाः भवेयुः तर्हि अवस्थाविशेषः नष्टः इति वा भवतु, अज्ञानं नष्टम् इति वा भवतु, तत्र अनुभवस्य उपपत्तिरस्ति। किन्तु यदि अवस्थाविशेषाः अज्ञानात् भिद्यन्ते तर्हि अज्ञानं नष्टम् इति अनुभवः न उपपद्येत इति केचन प्रश्नाः तत्र सन्ति। पश्यन्तु, पङ्क्तिं पठामि। ननु अवस्थाविशेषाणां, प्रायः अहं स्मरामि अत्र मया उक्तं, प्रिंटिंग मिस्टेक वर्तते, अस्माकं पुस्तके किञ्चित् अन्यथा अस्ति। अवस्थाविशेषाणाम् इत्येव भवेत्। अवस्थाविशेषाणाम् अज्ञान अभिन्नत्वे एक अज्ञानपक्षक्षतिः, अज्ञानभिन्नत्वे च साक्षाज्ञानेन निवृत्तिः न स्यादिति, अथवा न उपपद्येत इति। भ्रमोपादानत्वं च न स्यात्। तेषामिव रूप्यस्यैव उपादाननाशं विना नाशप्रसङ्गश्च स्यात्। शुक्त्यज्ञानं नष्टम् इति अनुभवविरोधश्च स्यात् इति चेत् उभयथापि दोषः न्यायामृतकारैः प्रदर्शितो वर्तते। तत्र इदं समाधानं स्मर्तव्यं। केवलम् अत्र नास्ति, सर्वत्रापि इदं समाधानम्। अवस्था अवस्थावतोः भेदः नाभ्युपगम्यते। अवस्था अवस्थावतोः तादात्म्यम् एव। इदमस्माभिः लोकेऽपि दृष्टं वर्तते। पुष्पं कदाचित् मुकुलितावस्थं भवति, कदाचित् विकसितावस्थं भवति। किं तयोः पुष्पत्वं नास्ति? अवस्था या कापि भवतु पुष्पत्वं तु अस्त्येव। मुकुलितावस्था वर्तते इत्येतावता तत्र पुष्पत्वं नास्ति इति न वक्तुं शक्यते। एवमेव विकसितावस्थापन्नं यत् तदपि पुष्पमेव। तर्हि अवस्था अवस्थावतोः तादात्म्यं वर्तते एव। तर्हि प्रकृतेऽपि अवस्थाविशेषाः ज्ञानात् भिद्यन्ते इति पक्षः अस्माभिः न स्वीक्रियते। अवस्थाविशेषाः अज्ञान अभिन्नाः इत्येव, तयोस्तादात्म्यम् एव अस्माभिः स्वीक्रियते। पश्यन्तु, इति चेत् न। यतः अवस्था तावत् अवस्थावतः अभिन्नैव। तर्हि अवस्थाविशेषाणाम् अज्ञान अभिन्नत्वम् इति प्रथमः पक्षः एव स्वीक्रियते। तर्हि एकाज्ञानपक्षक्षतिः इति तेन पृष्टमस्ति। एकाज्ञानपक्षक्षतिः इति यतो हि अवस्थाविशेषाः अनेके सन्ति। एते च अवस्थाविशेषाः अज्ञानात् अभिन्नाः सन्ति। तर्हि अज्ञानानि अपि अनेकानि भवेयुः इति उच्यते। तत्र समाधानम् उच्यते। अत्र अज्ञानैक्यं तु सर्वावस्थानुस्यूत एक आकारमादाय। इदं पश्यन्तु,
मृन्निर्मितानि मृण्मयानि पात्राणि यानि सन्ति, मृण्मयानि पात्राणि सन्ति, मृदेका एव इति चिन्त्यताम्। मृण्मयानि पात्राणि तु बहूनि सन्ति, तर्हि तेषां पात्राणां मृदभिन्नत्वं वर्तते वा इत्युक्ते मृदभिन्नत्वं वर्तते। तर्हि मृदः अनेकत्वम् इति न उच्यते, तत्र अनुस्यूतं मृत्वमेकं वर्तते खलु, तदादाय मृदः एकत्वव्यवहारो भवति। मृदेव मृदः अनेकत्वं स्वीकृत्य प्रयोजनं नास्ति, सर्वत्रापि मृत् मृत् मृद्घटः मृण्मयं पात्रम् इति प्रतीतिः वर्तते। तर्हि एकाकारम् आदाय अनुस्यूतः यः एकाकारः, अत्र कः एकाकारः इत्युक्ते न जानामि न जानामि इति सर्वत्र समानाकारकः अनुभवो वर्तते। घटं न जानामि, पटं न जानामि, ब्रह्म न जानामि, आत्मानं न जानामि इति एक न जानामि इति अयम् अंशः समानो वर्तते इति कृत्वा अनुस्यूतम् एक आकारमादाय एकत्व व्यवहारो भवति इति उच्यते। इति चेत् न, यतः अवस्था तावत् अवस्थावतः अभिन्ना एव। तर्हि अज्ञानैक्यं कथम्? एका ज्ञानपक्षक्षतिः इति खलु दोषः उक्तः, तस्य समाधानम् अज्ञानैक्यं तु सर्वावस्थानुस्यूतं, सर्वासु अवस्थासु अनुस्यूतः यः एकः आकारः न जानामि इत्याकारक प्रतीति विषयः तम् एकम् आकारम् आदाय अज्ञानस्य एकत्वं व्यवहर्तव्यं वर्तते इति अत्र समाधानम् उच्यते। तर्हि अन्ये दोषाः न सन्ति। इदानीम् अज्ञानत्वमेव वर्तते इति जातम्। अवस्थाविशेषाणामपि अज्ञानत्वम् अनुस्यूततया वर्तते इति खलु जातम्। तर्हि अवस्थाविशेषाणाम् अज्ञानत्वं वर्तते चेत् ज्ञानेन निवृत्तिरपि उपपद्यते। यत्तेन उक्तं ज्ञानाद् भिन्नाः चेत् ज्ञानेन निवृत्तिर्न स्यात्, किन्तु ज्ञानाद् अभिन्नाः इत्येव स्वीकृतम्। अवस्थाविशेषाणां अज्ञानत्वं वर्तते, तर्हि ज्ञानेन साक्षात् निवर्त्यत्वम् अपि उपपद्यते इति अग्रिमया पंक्त्या उच्यते। पश्यन्तु, एवञ्च अज्ञानावस्थायाः अज्ञानत्वेन न ज्ञानसाक्षान्निवर्त्यत्वाद्यनुपपत्तिः इत्युक्ते ज्ञाननिवर्त्यत्वम् उपपद्यते, ज्ञानसाक्षान्निवर्त्यत्व अनुपपत्तिः न, किन्तु उपपत्तिरेव वर्तते। कुतः? तेषामपि ज्ञानत्वम् अङ्गीकृतम्। मया किञ्चित् यदा उच्यते तदानीं प्रायः अश्रद्धया ज्ञानत्वं ज्ञानत्वम् इति बहुवारम् उक्तम्, अज्ञानत्वम् इति विवक्षितमस्ति। इदानीम् अवस्थाविशेषाणाम् अज्ञानत्वम् अङ्गीकृतम् इति कृत्वा तेषां ज्ञानसाक्षान्निवर्त्यत्वम् उपपद्यते, तत्र कापि अनुपपत्तिर्नास्ति इति जातम्। यत्तु तेन पृष्टमासीत् अवस्थाविशेषाणां तावत् उपादाननाशं विनैव नाशो भवति, तद्वत् रूप्यस्यापि उपादाननाशं विना नाशः भवतु इति तेन आपादितं। तत्र समाधानं वक्तव्यं। किं समाधानम् इत्युक्ते वैलक्षण्यमस्ति। अवस्थासु अज्ञानत्वं वर्तते, शुक्तिरूपे अज्ञानत्वं न वर्तते। इदमेव समाधानं। पश्यन्तु, पंक्तिं पठामि। यत्तु अवस्थाविशेषाणाम् इव रूप्यस्यैव उपादाननिवृत्तिं विना निवृत्त्यापादनं तत् अयुक्तम्। अज्ञाने एव ज्ञानस्य साक्षात् विरोधावधारणेन अज्ञान अवस्थायाः तदभिन्नायाः ज्ञान साक्षान्निवर्त्यत्व अर्हत्वात् न तु रूप्यादीनाम् अनीदृक्त्वात् इति। अनीदृक्त्वात् इत्युक्ते तेषाम् अज्ञान अभिन्नत्वं नास्ति, अवस्थानां तु अज्ञान अभिन्नत्वं वर्तते। तर्हि अज्ञानस्य साक्षाज्ञान विरोधित्वं वर्तते, तर्हि अज्ञानस्य साक्षाज्ञाननिवर्त्यत्वम् उपपद्यते। रूप्यस्य तु अज्ञानत्वं नास्ति, तर्हि रूप्यस्य निवृत्तिः वक्तव्या चेत् उपादाननाशं विना सा निवृत्तिः वक्तुं न शक्यते। अवस्थाविशेषाणाम् अज्ञान अभिन्नत्वात् अज्ञान अभिन्नानाम् अज्ञानत्वात् अज्ञानस्य च साक्षात् ज्ञान विरोधित्वात् तत्र उपादान निवृत्तिं विनापि निवृत्तिः उपपादयितुं शक्यते। किन्तु रूप्यस्य तथा न। रूप्यं न अज्ञानं,
किन्तु अज्ञानात् भिद्यते। रूप्यस्य साक्षात् ज्ञानविरोधित्वं नास्ति। रूप्यस्य ज्ञानेन निवृत्तिः वक्तव्या चेत् अत एव साक्षात् ज्ञानविरोधित्वं नास्ति इति कृत्वैव उपादाननाशं विना रूप्यस्य निवृत्तिर्भवतु इति वक्तुं न शक्यते इति आशयः अस्ति। पुनः पङ्क्तिं पठामि। पङ्क्तिः क्लिष्टा इति भाति चेदपि अर्थः एतावानेव वर्तते। एवञ्च अज्ञान अवस्थायाः अज्ञानत्वेन न ज्ञान साक्षात् निवर्त्यत्वाद्यनुपपत्तिः। यत्तु अवस्था विशेषाणाम् इव रूप्यस्यैव उपादान निवृत्तिं विना निवृत्त्यापादनं तत् अयुक्तम्। अज्ञाने एव ज्ञानस्य साक्षात् विरोध अवधारणेन इदम् अस्माभिः स्थलान्तरे दृष्टं। ज्ञानाज्ञानयोरेव साक्षात् विरोधः, अन्यत्र तु साक्षात् विरोधो नास्ति, किञ्चित् द्वारा एव विरोधः वक्तव्यः। अज्ञाने एव ज्ञानस्य साक्षात् विरोधावधारणेन अज्ञान अवस्थायाः तदभिन्नायाः इत्युक्ते अज्ञान अभिन्नायाः ज्ञान साक्षात् निवर्त्यत्वं युज्यते। ज्ञान साक्षात् निवर्त्यत्व अर्हत्वात् न तु रूप्यादीनाम् अनीदृक्त्वात्। रूप्ये अज्ञानत्वं नास्ति, अतः रूप्ये साक्षात् ज्ञान निवर्त्यत्वं न आयाति, औपादान निवृत्ति द्वारा एव निवर्त्यत्वम् आयाति इति आशयः। अनेक अज्ञान पक्षे तु एतादृश्यः शङ्काः एव न उपस्थिताः भवन्ति। एकाज्ञान पक्षमादाय एव इमे सर्वेपि प्रश्नाः। अनेकाज्ञान पक्षे तु न शङ्का अनेकाज्ञान पक्षे तु शङ्कापि न उदेति इति जातम्। ननु अस्मिन् पक्षे इत्युक्ते इदानीम् अज्ञानस्य अवस्थाविशेषाः भवन्ति, ते च अज्ञान अभिन्नाः वर्तन्ते इति अस्मिन् पक्षे कः प्रश्नः अस्ति इत्युक्ते एकया वृत्त्या सर्वतदज्ञानस्य निवृत्तिर्भवति वा एकतदज्ञानस्य निवृत्तिर्भवति वा इत्युक्ते शुक्त्याकारवृत्तिर्जाता चेत् शुक्त्यज्ञानस्य निवृत्तिर्भवेदिति वक्तव्यं, किन्तु कति अवस्थाविशेषाः स्वीकर्तव्याः? अनन्ताः। यावन्ति ज्ञानानि तावन्तः अवस्थाविशेषाः स्वीकर्तव्याः किल। तेन तेन अधिष्ठानज्ञानेन निवर्त्याः अवस्थाविशेषाः अनेके स्वीकर्तव्याः, अनन्ताः स्वीकर्तव्याः। वयं वक्तुं न शक्नुमः जीवने कतिवारं शुक्तिज्ञानं भविष्यति इति। अतः यावन्ति ज्ञानानि तावन्तः अवस्थाविशेषाः स्वीकर्तव्याः इति स्थितिः। अतः प्रश्नः शुक्तिज्ञानं यदा उत्पन्नं तदानीं सर्वतदज्ञाननिवृत्तिर्भवति वा एकतदज्ञाननिवृत्तिर्भवति वा, सर्वस्यापि अवस्थाविशेषस्य तद्विषयक अवस्थाविशेषस्य निवृत्तिर्भवति वा एकस्य तद्विषयक अज्ञानस्य निवृत्तिर्भवति वा इति प्रश्नः। समीचीनः प्रश्नः अस्ति। उभयथापि दोषः अस्ति इति उच्यते। ननु अस्मिन् पक्षे एकया वृत्त्या सर्वतदज्ञानस्य निवृत्तिः उत एकतदज्ञानस्य निवृत्तिः। आद्ये पुनः शुक्तेः कदापि अप्रकाशो न स्यात्। शुक्तिज्ञानेन सर्वोपि शुक्तिविषयक अवस्थाविशेषः निवृत्तः चेत् इतः परं सर्वदा शुक्तिः भायादेव। इत्युक्ते शुक्तेः अप्रकाशः कदापि न स्यात्, यतोहि शुक्तिविषयकः सर्वोपि अवस्थाविशेषः निवृत्तः वर्तते। तर्हि कदापि शुक्तेः अप्रकाशो न स्यात्। तथा च अनुभवविरोधः। पुनः अपि शुक्तेः अप्रकाशो भवति इति जानीमः वयं। तर्हि आद्ये पक्षे अयं दोषः अस्ति। आद्ये पुनः कथं पठनीयम्? आद्ये पुनः शुक्तेः कदापि अप्रकाशो न स्यात् इति। अस्तु, द्वितीयं पक्षं स्वीकुर्मः। इत्युक्ते एकतदज्ञाननिवृत्तिः, एकतदज्ञानस्य निवृत्तिः शुक्तिज्ञानेन। इत्युक्ते अनन्ताः शुक्तिविषयक अवस्थाविशेषाः सन्तु नाम, किन्तु शुक्तिज्ञानेन एकस्य अवस्थाविशेषस्य निवृत्तिर्भवति, अन्ये अवस्थाविशेषास्तु तत्रैव तिष्ठन्ति इति स्वीक्रियते चेत् ज्ञानकालेऽपि शुक्तेः भासः न स्यात्। यतोहि एकं निवृत्तं चेदपि अन्यत्तु आवरणं करोत्येव। एकः अज्ञान अवस्थाविशेषः शुक्तिज्ञानेन निवृत्तश्चेदपि अन्ये अवस्थाविशेषाः सन्ति खलु, तर्हि तैः झटित्य आवरणं क्रियते एव। तर्हि कदापि ज्ञानकालेऽपि शुक्तिः न प्रकाशेत इति
प्रश्नकर्तुः आशयः। पश्यन्तु, आद्ये पुनः शुक्तेः कदापि अप्रकाशो न स्यात्, अन्त्ये वृत्तिकालेऽपि प्रकाशो न स्यात्। वृत्ति वर्तते, शुक्तिज्ञानं वर्तते, तथापि शुक्तेः प्रकाशो न स्यात्। कुतः? एकम् एकः अज्ञान अवस्था विशेषः निवृत्तश्चेदपि अवशिष्टाः सन्ति खलु अनन्ताः, तैः आवरणं क्रियते एव। तर्हि वृत्तिकालेऽपि शुक्तेः प्रकाशो न स्यात्। कुतः? कारणं वदन्ति। एकस्य आवरणस्य निवृत्तौ अपि आवरणान्तर अनिवृत्तेः। एकस्य आवरणस्य निवृत्तिर्जाता चेदपि आवरणान्तरं तु अस्ति खलु। तर्हि आवरणान्तरं किं करोति? ते आवरणमेव करोति। तर्हि वृत्तिज्ञानकाले अपि शुक्तेः प्रकाशो न स्यात् इति प्रश्नः। तत्र उच्यते, इदं समाधानं स्मर्तव्यम्, अस्माकं प्रमेयविशेषः अयं वर्तते। द्वितीयपक्षः स्वीक्रियते इत्युक्ते शुक्तिज्ञानेन एकतदज्ञाननाशो भवति इति स्वीक्रियते। तदानीं प्रश्नः कः? अवशिष्टानि अज्ञानानि आवरणं कुर्युः न वा इत्युक्ते वृत्तिकाले न कुर्वन्ति, विद्यमानानि अपि वृत्तिकाले न आवृण्वन्ति इति उच्यते। पश्यन्तु, एकया वृत्त्या एकाज्ञाननाशेऽपि तया एव वृत्त्या आवरणान्तराणां प्रतिरुद्धत्वात् अयं नियमः। यदा शुक्तिज्ञानं वर्तते तदानीं तेन ज्ञानेन एकं शुक्तिज्ञानं नष्टम्, अवशिष्टानि शुक्तिज्ञानानि बहूनि सन्ति, किन्तु तस्मिन् काले तया वृत्त्या एकस्य यथा नाशः क्रियते अन्येषां प्रतिरोधः क्रियते। अन्येषां नाशः न क्रियते किन्तु प्रतिरोधः क्रियते। अतः तत्काले यावत् पर्यन्तं सा वृत्तिस्तिष्ठति तावत् पर्यन्तम् आवरणं विद्यमानानि अपि अज्ञानानि न शुक्तिम् आवृण्वन्ति इति। आवृण्वन्ति इति सम्यक् वा इत्यत्र मम इदानीं सन्देहो अस्ति। आवरणं न कुर्वन्ति इति भवतु। एकया वृत्त्या एकाज्ञाननाशे अपि तया एव वृत्त्या आवरणान्तराणां प्रतिरुद्धत्वात् यावत् सा तिष्ठति, यावत् पर्यन्तं सा तिष्ठति तावत् पर्यन्तं शुक्तेः प्रकाशः, तावत् प्रकाशः तस्याम् अपगतायां पुनः अप्रकाशश्च उपपद्यते इति। तत्र एकः दृष्टान्तः, अज्ञानस्य ज्ञानप्रागभावस्थानीयत्वात्। अज्ञानम् अस्माभिः भावरूपम् इत्युक्ते भावाभावविलक्षणं स्वीकृतं चेदपि तस्याः एकस्वभावस्तु ज्ञानप्रागभाववद् वर्तते। अस्माभिः यत् अज्ञानं स्वीकृतं तत् कीदृशं ज्ञानप्रागभाववद् वर्तते। इदं तु ग्रहणकवाक्यं, स्वयमेव सिद्धिकाराः तस्य अर्थं वदन्ति। इदानीं पश्यन्तु, नैयायिकानां मते ज्ञानप्रागभावाः कति स्युः? घटज्ञानस्य प्रागभावाः कति स्युः इत्युक्ते अनन्ताः स्युः इति तैरपि वक्तव्यं। यतोहि घटज्ञानानि कियन्ति जायन्ते इत्युक्ते वक्तुं न शक्यते। अधुना अस्मिन् जन्मनि कियन्ति घटज्ञानानि जायन्ते, अनन्तानि जायन्ते। तर्हि घटज्ञानप्रागभावाः अपि अनन्ताः स्वीकर्तव्याः। तर्हि यदा घटज्ञानं जायते तदानीं सर्वेषां घटज्ञानप्रागभावानां निवृत्तिरस्ति वा? नास्ति। एकस्य घटज्ञानप्रागभावस्य निवृत्तिः अस्ति, अन्ये घटज्ञानप्रागभावाः सन्ति किल? सन्ति। तर्हि ते सन्ति इति कृत्वा घटो न प्रकाशेत, घटज्ञानमेव न स्यात् इति वक्तुं शक्यते वा? तथा न। अनुभवविरोधेन यत्किञ्चित् आपाद्यते चेत् प्रतिबन्धी दातव्यः। अयं प्रतिबन्धी एव। यथा भवता ज्ञानप्रागभावस्थले व्यवस्था क्रियते तद्वदस्माभिः अज्ञानस्थले व्यवस्था क्रियते इति। घटज्ञानं यदा यावत् पर्यन्तमस्ति तावत् पर्यन्तं विद्यमानाः अपि अन्ये घटज्ञानप्रागभावाः प्रकाशं न रोद्धुं शक्नुवन्ति। तद्वत् प्रकृते अस्माभिः अपि योज्यते इति वदन्ति। पश्यन्तु, अज्ञानस्य ज्ञानप्रागभावस्थानीयत्वात् स्वयमेव वर्णनं कुर्वन्ति। यथा तव एकं ज्ञानम् एकमेव प्रागभावं नाशयति। प्रागभावम् इत्युक्ते स्वप्रागभावं नाशयति। कुतः? तन्नाशरूपेण उदयात्। प्रागभावनिवृत्तिरेव प्रतियोगी इति अस्माभिः पूर्वं दृष्टमस्ति। तन्नाशरूपेण उदयात् प्रागभावान्तरनिबन्धनम् अज्ञातत्वादिव्यवहारं च प्रतिबध्नाति। तदेव एकं ज्ञानम् एकस्य प्रागभावस्य नाशं करोति, प्रागभावान्तरस्य प्रतिबन्धं च करोति। अन्यथा प्रागभावान्तरं वर्तते इति कृत्वा न प्रकाशते इति व्यवहारः स्यात्।
तथा व्यवहारो न भवति खलु इति वदन्ति। यथा तव एकं ज्ञानम् एकमेव प्रागभावं नाशयति तन्नाशरूपेण उदयात्, क्वमा प्रागभावान्तरनिबन्धनम् अज्ञातत्वादिव्यवहारं च प्रतिबध्नाति तदेव ज्ञानम्। तथा ममापि एकं ज्ञानम् एकम् एव अज्ञानं निवर्तयति, अज्ञानान्तरनिबन्धनं च प्रयोजनं प्रतिबध्नाति इति किम् अनुपपन्नम्? अत्र का अनुपपत्तिः वर्तते? इदं सम्यक् एव। यथा भवता ज्ञानप्रागभावस्य स्वभावः स्वीक्रियते तद्वद् मया अपि अज्ञानस्य स्वभावः स्वीक्रियते। आचार्य, अत्र च एकस्य एव घटस्य अनन्ताः ज्ञानप्रागभावाः सन्ति। न भवन्ति। एकस्य एव घटस्य न भवति। एकस्य घटस्य प्रागभावः वा? हाँ, एकस्य घटस्य किन्तु अत्र अज्ञानपक्षे एकस्य शुक्तेः अज्ञानस्य अनन्ताः अवस्थाविशेषाः सन्ति। एकस्य शुक्तेः इत्युक्ते पश्यन्तु, तत्र वस्तुतः सम्बन्धभेदोऽपि वर्तते। इदानीम् एकस्य घटस्य इत्युक्ते तत्र घटः प्रतियोगी खलु। अत्र एकस्याः शुक्तेः इत्युक्ते तत्र शुक्तिः विषयः, सम्बन्धोऽपि भिद्यते खलु। शुक्ति अज्ञानस्य इत्युक्ते अज्ञानस्य विषयः शुक्तिः, न तु प्रतियोगी। शुक्त्यज्ञानम् इत्युक्ते अज्ञानस्य विषयः शुक्तिः इति खलु। हाँ, तत्तु सम्यक्। मम प्रश्नः अस्ति, एकः घटः अस्ति, तस्य एव घटस्य अनेकानि ज्ञानानि सन्ति। अहमपि तद् घटं सः घटं तं घटं जानामि, भवान् अपि तदेव घटं जानाति। तो एकस्य घटस्य यावत् कालं मया तद् घटं न ज्ञातं तावत् कालं घट ज्ञान प्रागभावस्य मम अस्ति। यावत् कालं भवान् न जानाति तावत् कालं तस्य एव घटस्य ज्ञान प्रागभावः अपि वर्तते। ज्ञानस्य प्रागभावः न तु घटस्य। हाँ, ज्ञानस्य प्रागभावः, ज्ञान प्रागभावः अत्र एकस्य एव घटस्य अनन्ताः घट ज्ञान प्राग अभावाः सन्ति। न, भवन्तः तत्र फोकस् कुर्वन्ति एकस्यैव घटस्य इति। अहं वदामि घटस्य इति अपेक्षा नास्ति, ज्ञानस्य खलु। यथा घटप्रागभावाः अनेके स्युः, घटप्रागभावाः अपि अनेके, तत्र प्रतियोगीभूतः एकः घटः न, तत्तद्व्यक्तिभेदः। तद्वदेव घटज्ञानस्य एकस्यैव अनेके प्रागभावाः इति न उच्यते, तत्रापि ज्ञानं भिद्यते। इत्युक्ते प्रतियोगी प्रागभावस्य यः प्रतियोगी सः एकः कदापि न भवति। अत्यन्ताभावस्य यः प्रतियोगी सः एकः, किन्तु ध्वंसस्य वा प्रागभावस्य वा प्रतियोगी तत्तत् स्थले भिद्यते एव, कोऽपि क्लेशो नास्ति तत्र। इत्युक्ते एकस्यैव घटस्य एकः एव प्रागभावः भवितुमर्हति। तद्वदेव घटज्ञानस्य एकस्य एकः एव प्रागभावः, अन्यः प्रागभावः अन्यस्य घटज्ञानस्य एव सः, न तस्यैव घटज्ञानस्य। एकघटज्ञानस्य अथवा घटज्ञानस्य इति स्वीकरोमि, घटज्ञानस्य एकः एव प्रागभावः भवितुमर्हति, अन्यस्य घटज्ञानस्य अन्यः प्रागभावः भवति। प्रागभावस्य प्रतियोगी इत्युक्ते प्रागभावस्य प्रतियोगिनः तत्तद् व्यक्तयः अनन्ताः। यद्यपि प्रतियोगितावच्छेदकम् एकं घटत्वं वा ज्ञानत्वं वा इति उच्येत, किन्तु व्यक्तिस्तु भिद्यते। एकस्य घटस्य अनेके प्रागभावाः न भवितुमर्हन्ति, तद्वत् घटज्ञानस्यापि अनेके प्रागभावाः न भवन्ति। किन्तु एकस्य एव घटस्य अनेकानि घट ज्ञानानि भवितुम् अर्हति। अस्तु, तेन घट ज्ञान प्राग अभावः, घट अज्ञानं, तेषां साम्यम् अत्र कथितम् अस्ति न। घट ज्ञान प्राग अभावः, घट ज्ञान प्रागभावः, घट अज्ञानं, घट अज्ञानं, तेषां साम्यम् अत्र वर्णनं क्रियते। सो घट ज्ञान प्राग अभावः एकस्य एव घटस्य अनेकानि भवितुं शक्नुवन्ति
न न न, प्रागभावस्य प्रतियोगी तत्र तत्र भिद्यते एव। कथम एकं भवति? प्रागभावस्य प्रतियोगी भिद्यते एव। घट ज्ञानम, तो घट ज्ञान वन, घट ज्ञान हाँ, टू, घट घटज्ञानं ज्ञान वन घटज्ञानं टु इत्येव वक्तव्यम्। एकस्य एव घटस्य। तत् सः घटः विषयः, तदन्यत् कस्यापि घटस्य भवतु, घटज्ञानं प्रतियोगी भिद्यते खलु। प्रागभावस्य प्रतियोगी घटो नास्ति, घटज्ञानं वर्तते, तत्तु भिद्यते एव। ठीक है। एवम्। अस्तु, इदानीं किं जातं? हाँ, अत्र प्रतिबध्नाति प्रतिबध्नाति इति बहुवारम् उक्तं। तत् प्रतिबन्धकत्वं कीदृशम् इति एका शङ्का। अज्ञानान्तरनिबन्धनं च प्रयोजनं प्रतिबध्नाति इति अस्ति। उदाहरणनिरूपणावसरेऽपि अज्ञातत्वादिव्यवहारं च प्रतिबध्नाति इति अस्ति। तर्हि प्रतिबन्धकत्वं कीदृशं विवक्षितम् इति एकया पङ्क्त्या स्वकीयं मतं स्फुटीकुर्वन्ति। तत्र किं जातं? नैयायिकानां मते प्रतिबन्धकत्वम् अन्यादृशं, मीमांसकानां मते प्रतिबन्धकत्वम् अन्यादृशं। प्रतिबन्धकस्य लक्षणमेव तैः अन्यथा उच्यते। किन्तु अत्र प्रतिबन्धकत्वम् उभयसाधारणं विवक्षितम् इति सूचयन्ति। इत्युक्ते तत्र कलहः मास्तु इति। एतादृशप्रतिबन्धकत्वं वा तादृशप्रतिबन्धकत्वं वा इति कलहो मास्तु। उभयसाधारणं प्रतिबन्धकत्वम् एकेन वाक्येन वक्तुं शक्यते। नैयायिकानां मते प्रतिबन्धकं नाम किम् इति प्रश्ने सति कारणीभूताभावप्रतियोगित्वम् इति, प्रतिबन्धक अभावस्यापि कारणसामग्र्यां प्रवेशः नैयायिकैः कृतः वर्तते। मीमांसकैः किमुच्यते? सकलसामग्री सत्त्वेऽपि यद्वशात् कार्यं न जायते तदेव प्रतिबन्धकम् इति मीमांसकैः उच्यते। तर्हि लक्षणं भिद्यते खलु इत्युक्ते उभयसाधारणम् एकं लक्षणं सिद्धिकारैः अत्र उक्तं। किमस्ति? अत्र च प्रतिबन्धकपदेन, तत्रापि मुद्रणदोषः अस्ति अस्माकं पुस्तके, प्रतिबन्धपदेन इति अस्ति, तत् प्रतिबन्धकपदेन इति अपेक्षितम्। अत्र च प्रतिबन्धकपदेन कार्य अनुत्पत्तिप्रयोजकत्वं कारणाभाव प्रतिबन्धक साधारणम् अभिहितम्। अतः तद्विषये महती चर्चा न कर्तव्या। कारणाभाव रूपं प्रतिबन्धकं स्वीक्रियते वा, मीमांसकैः यादृशं प्रतिबन्धकत्वं स्वीक्रियते तदत्र स्वीकर्तव्यं वा इत्युक्ते उभयसाधारणं कार्य अनुत्पत्तिप्रयोजकत्वं। कार्यस्य अनुत्पत्तिं प्रति यत् प्रयोजकं तत् प्रतिबन्धकम् इदं लक्षणं स्वीक्रियते चेत् नैयायिकानां मतेऽपि तद् योजयितुं शक्यते, मीमांसकानां मते अपि योजयितुं शक्यते। तादृशं प्रतिबन्धकत्वम् अत्र विवक्षितम् अस्ति। एवम् अवस्थाविशेषपक्षेऽपि प्रकाशाप्रकाशौ उपपादनीयौ। इदं किमर्थम् उक्तम् इत्युक्ते तत्र शक्त्यभिभवं स्वीकृत्य या प्रक्रिया, तूलाज्ञाननाशं स्वीकृत्य या प्रक्रिया, अवस्थाविशेषप्रत्यवाद्वा इति यदुक्तं, सर्वत्रापि प्रकाशः अप्रकाशश्च अनया प्रक्रिया तदवच्छेदेन आवरणभङ्गो भवति इति स्वीकृत्य उपपादनीयः इति सिद्धिकाराणाम् आशयः। एवम् अवस्थाविशेषपक्षे अपि प्रकाश अप्रकाशौ उपपादनीयौ। इतः परं सः प्रश्नः, अमूर्तस्य अज्ञानस्य किं संवेष्टनं वा अपसरणं वा शक्यते वा इति प्रश्नः वर्तते। एवम् अमूर्तस्य अज्ञानस्य प्रश्नः अस्माभिः योजनीयः। सिद्धिकारेषु साक्षात् उत्तरम् उच्यते। प्रश्नः कः? अज्ञानस्य अमूर्तत्वात् कटवत् संवेष्टनम् अपि न शक्यते, भीरुभटवद् अपसरणमपि न शक्यते। मूर्तस्य खलु अपसरणं वा संवेष्टनं वा, अज्ञानस्य तु अमूर्तत्वं वर्तते। इत्युक्ते द्रव्यत्वमेव नास्ति चेत् मूर्तत्वं वा कथं तत्र सम्भावयितुमेव न शक्यते। द्रव्यत्वं खलु अपेक्षितम्। अत्र ज्ञानाज्ञानयोः गुणस्थानीयत्वं स्वीकृत्य प्रश्नः। एवम् अमूर्तस्य तस्य समाधानं किम् उच्यते इत्युक्ते अपसरणं वा संवेष्टनं वा इति गौणप्रयोगः। कटस्य यथा संवेष्टनं क्रियते तद्वद् अज्ञानस्य संवेष्टनं भवति वा, सैनिकानाम् अपसरणं तद्वद् अपसरणम् इति न विवक्षितमस्ति। सः गौणप्रयोगः। कार्य अक्षमत्वं, संवेष्टितेन पटेन किमपि कार्यं कर्तुं शक्यते वा? कटस्य प्रसारणं क्रियते चेत् तत्र उपवेशनादिकं सम्भवति। स एव कटः संवेष्टितः चेत् तेन यत् कार्यं साधनीयं तत् न कर्तुं शक्यते। कार्य अक्षमत्वम्। एवमेव सैनिकानां तत्र अपसरणं जातं चेत् तैः युद्धं न कर्तुं शक्यते इत्याशयः। कार्य अक्षमत्वम् इति गुणयोगेन सः गौणप्रयोगः क्रियते। अपसरणं संवेष्टनम् इति सर्वोऽपि गौणप्रयोगः इति सिद्धिकारैः तत्र समाधानम् उच्यते। पश्यन्तु, एवम् अमूर्तस्य अज्ञानस्य यद्यपि
दण्डादिना गवादीनाम् इव अपसरणम् करादिना कटादीनाम् इव संवेष्टनं न संभवति। तत्र दण्डेन गवादीनाम् अपसरणं क्रियते तद्वदेव वृत्त्या अज्ञानस्य अपसरणं क्रियते इति अज्ञानस्य अमूर्तत्वे न संभाव्यते। एवमेव करादिना पटादेः संवेष्टनं यथा कर्तुं शक्यते तद्वदेव अज्ञानस्य न कर्तुं शक्यते, न संभवति। तथापि कार्य अक्षमत्वसाम्येन आवरण संवेष्टन पक्षौ योजनीयौ इत्युक्ते गौणप्रयोगः सः कार्य अक्षमत्वं विवक्षितं वर्तते। तत्र उदाहरणमेकमुच्यते। यथा हि उत्तेजक अभाव सहकृतस्य मणेः प्रतिबन्धकतायाम् उत्तेजक सत्त्वे प्रतिबन्ध कार्य अक्षमत्वं। तत्रापि मुद्रणदोषः अस्ति मम पुस्तके। प्रतिबन्धक कार्य अक्षमत्वम् इति मुद्रितं, तथा सम्यक् नास्ति। प्रतिबन्ध कार्य अक्षमत्वम् इति अपेक्षितं। प्रतिबन्ध कार्य अक्षमत्वम् इति अपेक्षितम्। इदम् उदाहरणम् अत्यन्तं प्रसिद्धमस्ति। वह्नेः दाहकत्वं वर्तते इति वयं जानीमः। तत्र चन्द्रकान्तमणिः इति कश्चिन् मणिः वर्तते शास्त्रप्रसिद्धः। चन्द्रकान्तमणि समवधाने वह्निः दाहं न जनयति। तर्हि चन्द्रकान्तमणि विशिष्टः वह्निः दाहं न जनयति। किन्तु तत्रैव सूर्यकान्तमणिवैशिष्ट्यमपि आगतं चेत् सः मणिः तादृशस्थले दाहं जनयति। इत्युक्ते प्रतिबन्धकं स्वकार्यं न करोति, कार्य अक्षमं भवति। चन्द्रकान्तमणिः दाहस्य प्रतिबन्धकः, किन्तु कीदृशः चन्द्रकान्तमणिः? सूर्यकान्तमणि अभाव विशिष्टः चन्द्रकान्तमणिः विवक्षितः अस्ति अत्र। सूर्यकान्तमणिः यदि वर्तते तर्हि चन्द्रकान्तमणिना किमपि कर्तुं न शक्यते इति। तर्हि प्रतिबन्धकपदेन चन्द्रकान्तमणिः, उत्तेजकपदेन सूर्यकान्तमणिः, इदं मनसि निधाय पङ्क्तिसमन्वयः कर्तुं शक्यते। यथा हि उत्तेजक अभाव सहकृतस्य मणेः, उत्तेजकः सूर्यकान्तमणिः, तस्य अभावः सहकृतः मणिः चन्द्रकान्तमणिः। सः मणिः एव दाहस्य प्रतिबन्धकः। सूर्यकांत विशिष्टः मणिः दाहस्य प्रतिबन्धं कर्तुं न शक्नोति, किन्तु सूर्यकान्तमणि अभाव विशिष्टः मणिः एव दाहस्य प्रतिबन्धं कर्तुं शक्नोति। यथा हि उत्तेजक अभाव सहकृतस्य मणेः प्रतिबन्धकतायाम् उत्तेजक सत्त्वे प्रतिबन्ध कार्य अक्षमत्वं। सूर्यकान्तमणिः वर्तते चेत् चन्द्रकान्तमणिना प्रतिबन्धः कर्तुं न शक्यते। कार्य प्रतिबन्धरूपं यत् कार्यं तत्र अयं क्षमः न भवति, तादृशं कार्यं कर्तुम् असमर्थो भवति। तथा वृत्त्यभाव सहकृतस्य अज्ञानस्य प्रतिबन्धकतायां वृत्तौ सत्यां तत्कार्य अनुदयः इति द्रष्टव्यम्। यदा वृत्तिर्वर्तते तदानीं विद्यमानमपि अज्ञानम् आवरणं कर्तुं न शक्नोति। यदा सूर्यकान्तमणिः वर्तते तदानीं विद्यमानोऽपि चन्द्रकान्तमणिः दाहस्य प्रतिबन्धं कर्तुं न शक्नोति, इत्युक्ते स्वकार्यं कर्तुं न शक्नोति। तद्वदेव वृत्तिदशायाम् अज्ञानं स्वकार्यं कर्तुं न शक्नोति, आवरणं कर्तुं न शक्नोति इत्याशयः। यथा हि उत्तेजक अभाव सहकृतस्य मणेः प्रतिबन्धकतायाम् उत्तेजक सत्त्वे प्रतिबन्ध कार्य अक्षमत्वं, तथा वृत्त्यभाव सहकृतस्य अज्ञानस्य प्रतिबन्धकतायां वृत्तौ सत्यां तत्कार्य अनुदयः। तत्कार्यम् इत्युक्ते आवरणरूपकार्यं, तस्य उदयो न भवति, तत्कार्य अनुदयः इति द्रष्टव्यम् इति जातम्। इतः परं यः प्रश्नः अस्ति सः प्रश्नः पूर्वम् अपि पृष्टः अस्ति, तस्य समाधानमपि उक्तमस्ति। इदानीं तु स एव प्रश्नः शब्दान्तरेण प्रकारान्तरेण न्यायामृतकारैरुच्यते। पश्यन्तु कः प्रश्नः अस्ति। ननु चैतन्यस्य निरवयवत्वात् तदेकदेशेन प्रकाशो न युज्यते। प्रश्नस्तु समीचीनः, किन्तु तस्य कियत्पर्यन्तम् इत्युक्ते अन्ततो गत्वा यः प्रश्नः सः अस्माभिः प्राक् अवलोकितः एव वर्तते। प्रश्नः कः? चैतन्यं सावयवं वा निरवयवं वा? सावयवत्वे अनित्यत्वं स्यात्, निरवयवत्वम् अवश्यं स्वीकर्तव्यं, श्रुत्यापि तथैव उक्तं। तर्हि एकदेशेन प्रकाशते इति कथं? चैतन्यं यदि निरवयवं तर्हि एकदेशावच्छेदेन चैतन्यस्य प्रकाशो भवति। कश्चित् देशो वर्तते चेत् खलु एकदेशावच्छेदेन प्रकाशो भवति इति वक्तव्यं। चैतन्यस्य निरवयवत्वात् कथम् एकदेशावच्छेदेन प्रकाशः इति प्रश्नकर्तुः आशयः। ननु चैतन्यस्य निरवयवत्वात् तस्य एकदेशेन प्रकाशः न युज्यते इति प्रश्नः।
किन्तु मध्ये एका शङ्का कर्तुं शक्यते, आकाशस्यापि निरवयवत्वं वर्तते, तथापि तस्य घटावच्छिन्नत्वम् इति एकदेशः, घटावच्छिन्नाकाशः इत्युक्ते आकाशस्य एकदेशः इति व्यवह्रियते खलु, तद्वत् प्रकृतेऽपि अस्तु इति उच्यते। मध्ये शङ्का क्रियते तथा। अथ आकाशे इव तत्तदर्थावच्छिन्नत्वम् एकदेशशब्दार्थः यदा मया किं चैतन्यस्य एकदेशः अभिव्यज्यते इति व्यवहारः क्रियते, सः कीदृशः व्यवहारः इत्युक्ते आकाशस्य एकदेशः तत्तदवच्छिन्नः आकाशः इति यथा उच्यते तादृशः चैतन्येऽपि व्यवहारः कर्तुं शक्यते किल इति मध्ये शङ्का। समाधानं पूर्वपक्षी स्वयमेव कथयति, ननु चैतन्यस्य निरवयवत्वात् तस्य एकदेशेन प्रकाशः न युज्यते इति मेन प्रश्नः। एतदुपरि अथ इत्यारभ्य केनचित् शङ्का क्रियते। अथ आकाशे इव तत्तदर्थावच्छिन्नत्वम् एकदेशशब्दार्थः इति यदि उच्येत तर्हि पूर्वपक्षी पुनरपि आपादयति, तर्हि न आगन्तुक पदार्थावच्छिन्न चैतन्यम् अनादि अज्ञानस्य विषयः निर्विषयस्य आवरणस्य अयोगात् इति। तर्हि एतावत् तत्र घटाकाशः इत्युक्ते कदा व्यवह्रियते? आकाशस्तु पूर्वमेव वर्तते, घटः यदा जायते तदानीं सः घटावच्छिन्नाकाशः इति उच्यते। तद्वत् अनादि चैतन्यं वर्तते एव, अनादि अज्ञानमपि वर्तते एव, किन्तु यदा किञ्चित् अवच्छेदकम् उत्पन्नं तदानीं घटावच्छिन्नं चैतन्यमिति व्यवह्रियते। आगन्तुक पदार्थावच्छिन्नं चैतन्यमिति तदा वक्तुं शक्यते, किन्तु आगन्तुक पदार्थावच्छिन्नं चैतन्यमित्युक्ते तत् पश्चादागतं खलु। पूर्वं तु निरवच्छिन्नं चैतन्यम् आसीत्, यदा आगन्तुकः कश्चित् पदार्थः आगतः तदानीम् आगन्तुक पदार्थावच्छिन्नं चैतन्यम् आगतं। तर्हि तावत् पर्यन्तम् अज्ञानं निर्विषयमासीत् इति वक्तव्यं वा इति पृच्छति। तर्हि आगन्तुक पदार्थावच्छिन्न चैतन्यम् अनादि अज्ञानस्य विषयः इति वक्तुं न शक्यते। अज्ञानस्य अनादित्वं वर्तते, तदज्ञानं कम् आवृणोति इत्युक्ते आगन्तुक पदार्थावच्छिन्नं चैतन्यम् आवृणोति इति सम्यक् भवति वा? नैव भवति खलु इति। अस्तु, तावत्पर्यन्तं तर्हि किं करोति अज्ञानं? निर्विषयस्य आवरणस्य अयोगात्। पूर्वं तु अज्ञानमे आसीत्, चैतन्यस्य आवरणं तु न करोति इति स्यात्। निर्विषयस्य आवरणस्य अयोगात् प्राक् अनवच्छिन्नावरणम् एव इदानीम् अवच्छिन्नावरणं जातमित्यपि न, एवं वक्तुं शक्यते वा इति। पूर्वपक्षी एव एकैकां कोटिम् उत्थापयति, एवं वक्तुं शक्यते वा? न वक्तुं शक्यते। तर्हि प्रकारान्तरेण वक्तुं शक्यते वा? न वक्तुं शक्यते इति। वस्तुतः अस्य समाधानम् अस्माभिः बहुवारमेव उक्तमस्ति। निरवच्छिन्न चैतन्ये एव आवरणं वर्तते, तत्र जडं कल्पितमिति कृत्वा तयोः सामानाधिकरण्यं जातम्, अनन्तरम् अस्माभिः व्यवहारः क्रियते जडावच्छिन्नं चैतन्यम् अज्ञानेन आवृतम् इति समाधानम् अत्रापि। किन्तु प्रश्नः सम्यक् कृतः अस्ति, चैतन्यस्य निरवयत्वात् एकदेशेन आवरणं वा एकदेशेन आवरणभङ्गो वा इति कथं वक्तुं शक्यते? तत्र मध्ये शङ्का। अथ आकाशे इव तत्तदर्थावच्छिन्नत्वम् एकदेशशब्दार्थः, तर्हि न आगन्तुक पदार्थावच्छिन्न चैतन्यम् अनादि अज्ञानस्य विषयः निर्विषयस्य आवरणस्य अयोगात् प्राक् अनवच्छिन्नावरणमेव इदानीम् अवच्छिन्नावरणं जातम् इत्यपि न, अवच्छिन्न चैतन्य ज्ञानेन एव अनवच्छिन्न आवरणनाशापत्तेः इति। एतेन व्यक्तितः पूर्वं जातिरिव विषयात् पूर्वम् अज्ञानम् अस्ति इति निरस्तम्। तत्र अस्माकं प्राचीनग्रन्थेषु विषयात् पूर्वम् अज्ञानम् अस्ति इति प्राचीनाचार्यैः उक्तम्। इदं न युज्यते इति न्यायामृतकाराणाम् आशयः अस्ति। एतदुपपादनार्थं कश्चित् समयः अपेक्षितः। अद्य उपपादनं करोमि चेत् केवलं प्रश्नः एव स्यात्। यद्यपि उत्तरम् अस्माभिः ज्ञातमेव, तथापि अयम् अंशः अस्माभिः श्वः द्रष्टव्यः वर्तते। श्वः प्रायः इदं प्रकरणं परिसमाप्यते, यतोहि अयम् अन्तिमः प्रश्नः। अस्य प्रश्नस्य उत्तरम् आगतं चेत् तदयम् अत्र निष्कर्षः इति। अन्ततो गत्वा पुनः का प्रक्रिया एतावत्पर्यन्तम् आगता अस्ति इति निष्कर्षरूपेण श्वः तत्र पश्यामः। यदि कोऽपि प्रश्नः अस्ति तर्हि अवश्यं पृच्छन्तु, अन्यथा अधुना समापयामः। नास्ति आचार्य।
नास्ति। एवम् इतोपि दिनत्रयं वर्तते। श्वः हाँ तु हाँ अयं विचारः समाप्यते, ततः हाँ। पश्चात् दिनद्वये किं कर्तुं शक्यते इति चिन्तयामः। अस्तु, अधुना समाप्यते। मायाकल्पितमातृका मुखमृषाद्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकश्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।